गोदा कल्याण महोत्सव निर्विघ्न आरंभ मुहूर्त प्रस्तुतिंची Thank you.
तस्मादुदकमुच्यते आपभद्रतीव्रसु मधुपुष्यामोहिमः प्राणेन सहस्रसागरं आजीवेभ्यः मनसोत्साह संप्रदा विगमः यजमानस्य संप्रदा विगमः विशेषविशिष्टाय अस्यां सुविधौ तदेवस्य भगवतो नारायणस्य श्रीदेवी आलय प्रांगणौ श्री योगा सहित श्रीनिवास ब्रह्मण्य शांति कल्याण महोत्सव कर्मणि न्यूनाकृतदोषों द्वारा कार्य साधुके साधु प्रसाद सिद्ध भगवतो नारायणस्य या तत्सम असौख्य दोष निवृत्ति द्वारा कार्य साधुके साधु प्रसाद सिद्ध अनंत नमः ओम नागराज नमः शेषाय नमः इदं आसनं शेषाय नमः इदं आसनं शेषाय नमः आदयो आद्यं समर्पया शेषाय नमः सहस्रशीर्षे नमः ओम भद्राय नमः ओम नागराजाय नमः शेषाय नमः नागाविधबलिवरा अस्मत्प्राप्तदां समर्पयामि शेषाय नमः
पुष्पैक पूजयामि ओम सूर्याय ओम ब्रह्मण्य महेंद्राय भाव तैर भाव यमाय भगवान गुणांग वायुय कुबेर ईशान्य भाव दिक्पालकांतता समितिस्य अधिदेवता समिति सहस्रचरण ग्रह अधिदेवता उपजः पाद चरणारविंदयो नानाविध परिमल पत्र पुष्पार्चनान् समर्पयामि इमे धूपानि सुरभिनो दिव्य धूपानि शाश्वताः साक्षात्कार प्रत्यक्ष दीपं दर्शयामि अहमस्मिन् ब्रह्मजातस्य पूर्वं दीपं दर्शयामि धूपदीपानन्तरं शुद्ध अर्घ्यं निवेदयामि आचमनं समर्पयामि अवसरार्थं फलोपहारार्थं आर्द्र लक्ष्मीनारायण ध्यान सावधान स्वस्ति स्त्रीकल्पत्व कामधवी देवासुरस्तारकस्य विविधग्रह मुहूर्त सुमुहूर्त अस्तु गोविंदा गोविंदा अब कुमारा राधा कृष्ण ध्रुवं देना जगन्ना ध्रुवं देवो बृहस्पतिः ध्रुवं चन्द्रस्य भूत्या राष्ट्रं धारयतमां ध्रुवं ध्रुवम् अयं मुहूर्तस्तु मुहूर्तो अस्तु ध्रुवं देना जगन्ना ध्रुवं देवो बृहस्पतिः ध्रुवं चन्द्रस्य भूत्या राष्ट्रं धारयतमां ध्रुवं ध्रुवम् माता पुत्राः विश्वे देवा इह वा भगवाना रक्षका गोविंदा ध्रुवं तेना च वरुणा ध्रुवं देवो बृहस्पतिः ध्रुवं चन्द्रस्याग्निश्च राष्ट्रं धारयतमां ध्रुवं ध्रुवम् अयं मुहूर्तस्तु मुहूर्तो अस्तु ॐ सखीयस्य नक्षत्राणि प्रेरणादि रतिरभया प्रताप्यायो वरुणो विक्रमा कुबेरो वदक्षय श्री सर्वाभ्य गुणाभ्य मनसे रक्षतु स्वां संकल्याद्भुतगात्राय कान्तमलाय श्रीमद्वेङ्कटनाथाय सुखयास्तु मंगलम गोविंदा गोविंदा अब कुमारा राधा कृष्ण गोविंदा गोविंदा ఆవిడిచ్చారు ఈ ఆవుని ఈ ఆవునే మీరు దానం చెందుగా వెండి స్వరూపంగా ఉన్నటువంటి రజత స్వరూపంగా ఉన్నటువంటి ఆవు
कन्यादानस्य करिष्ये आदौ निर्विघ्नप्रसादपरित्यर्थं मनोरचक्षुभवति रत्नस्य गोदानस्य करिष्ये दानं ददामि यज्ञो वै बद्धता काशुदस्याचार्य सत्यमाच्युतम् अदामनेन पवित्राः आवराज्ञं विराजोदोः सुविराजोदोहमसि वैपद्याः ॐ आमावस्य प्रचलप्रसवरामां तद्गमात्राचमासो Ay, masuk పెట్టండి masuk పెట్టు यज्ञो वर्धतां यज्ञो वै वर्धतां अशक्तिर्माता सुविदासुपुत्रा अमृतां करिष्ये कार्यकुण्डल ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద కుమార दां ददामि यज्ञो वर्धतां यज्ञो वै वर्धतां अशक्तिर्माता सुविदासुपुत्राः बहुध्येव प्रशति वृष्टियं करिष्ये कन्यां कनकसम्पन्नां कनकाभरणविहितां दास्वामि विष्णुतुभ्य सम्प्रदा इदं न मम అక్షరాలు వేసుకొని అందులో పాలు పోసుకోండి పాలు పక్కన మీద మూత వేసి కొంచెం చెత్త పట్టుకోండి మూత వేసి अला भगवतो महापुरुषस्य श्रीमद्आदिनारायणस्य अचिन्त्य परिमितस्य विद्याप्रियमाणस्य महाजरोहस्य मध्ये परिभ्रमणानेककोटि ब्रह्माणि अप्तेजो वायुव्याकाश महाज्ञ सप्तवर्णाभूते अस्मिन् महते ब्रह्माण्डे आधारसिद्धिवराह कूर्मानान्ताष्ट दिग्गजोपरि प्रतिष्ठिता अतल वितल सुतल तलातल रसादे भूलोके भूवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोक षण्लोकानामलोभागे महानारायणस्य फणिराजस्य शेषस्य सहस्राफणिमण्डलमण्डिते ऐरावत सुन्दरीक वामन पूर्णाञ्जिल पुष्टदन्त सार्वभौम सुप्रतीकाख्याष्ट दिग्गन्ति सुन्दा तन्दोत्कण्डिते अमरावती बीजोवती संयवती रक्षोवती सिंधुवती गंधवती यशोवती चेष्ट देवपुरी विधि विराजिते इंद्र अग्नि यमन